इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। प्रशासनेन प्रधानमन्त्री निर्धन कल्याण खाद्यान्न योजना 5 वर्षाणि यावत् संवर्धिता। एतदर्थं निर्धनेभ्यः निःशुल्करूपेण खाद्यान्नं प्रतिमासं प्रदास्यते। केन्द्रीय मन्त्रिमण्डलेन महिला स्वयं सहाय्य समूहेभ्यः ड्रोन इत्याख्यं यन्त्रम् उपलब्धयितुं केन्द्रीययोजनायै स्वीकृतिः प्रदत्ता। तेलंगानाराज्ये श्वः राज्यविधानसभानिर्वाचनाय सर्वाः सज्जताः सम्पूरिताः। प्रधानमन्त्री नरेन्द्रमोदी उत्तराखण्डे सिल्क्यारसुरङ्गायाः बहिः आगतैः श्रमिकैः सह वार्तां कृतवान्। कथितवान् च यत् अनेन साहाय्याभियानेन अद्भुतसमूहकार्यम् उद्धृतम्। अपि च अमेरिकादेशेन भारतीयछात्रेभ्यः कीर्तिमत्स्वरूपं 40,000 पारगमनपत्राणि वितरितानि। अथ वार्ताः विस्तरेण। प्रशासनेन प्रधानमन्त्री निर्धन कल्याण खाद्यान्न योजना अग्रिमवर्षस्य जनवरी मासस्य प्रथमदिनाङ्कतः 5 वर्षाणि यावत् संवर्धिता। अस्याः योजनायाः अन्तर्गतं 81 कोटि निर्धनेभ्यः 5 किलोग्राममितं खाद्यान्नं प्रतिमासं प्रदास्यते। नवदिल्ल्यां वार्ताहरैः समं संवादं साधयन् केन्द्रीय सूचना प्रसारणमन्त्री अनुराग सिंह ठाकुरः केन्द्रीयमन्त्रिमण्डलस्य अस्य निर्णयस्य घोषणां कृतवान्। अपरत्र केन्द्रीयमन्त्रिमण्डलेन महिला स्वयं सहाय्य समूहेभ्यः ड्रोन इत्याख्यं यन्त्रम् उपलब्धयितुं केन्द्रीययोजनायै स्वीकृतिः प्रदत्ता। श्री ठाकुरः निगदितवान् यत् अस्याः योजनायाः अन्तर्गतम् आगामिषु 3 वित्तीयवर्षेषु 50,000 चयनितेभ्यः स्वयं सहाय्य समूहेभ्यः ड्रोन यन्त्रं प्रदास्यते, यस्योपयोगः कृषिसम्बद्धसेवाभ्यः कृषकेभ्यः शुल्करूपेण प्रदास्यते। तत्रैव अस्यै योजनायै 61,1200 कोटि रूप्यकाणि आवण्टितानि। श्री ठाकुरः इदमपि कथितवान् यत् केन्द्रीयमन्त्रिमण्डलेन 16 वित्तायोगस्य कार्येभ्यः दायित्वेभ्यश्च स्वीकृतिः प्रदत्ता। तेलंगानाराज्ये श्वः भविष्यमाणे राज्यविधानसभानिर्वाचने स्वतन्त्रं निष्पक्षं च मतदानं सुनिश्चित्य सर्वाः आवश्यकसज्जताः सम्पूरिताः। एतदर्थम् अद्य सायङ्कालं यावत् नैर्वाचनिकदलानि प्रस्थास्यन्ते। 19,100 विधानसभासनाय मतदानं श्वः प्रातः 7 वादनतः सायङ्काले 6 वादनपर्यन्तं भविष्यति। राज्ये 55,635,000 मतदानकेन्द्रेषु 26,00,000 मतदातारः स्वकीयमताधिकारस्य प्रयोगं करिष्यन्ति। तेषु 12,000 मतदानकेन्द्राणि मुख्यरूपेण चिह्नितानि सन्ति। निर्वाचनायोगेन राज्ये विस्तृताः सुरक्षाव्यवस्थाः कृताः, येन हि निष्पक्षं स्वतन्त्रं च मतदानं सुनिश्चितं भवेत्। महाराष्ट्र, कर्णाटक, आन्ध्रप्रदेश राज्यान् समेत्य सर्वाणि राज्यानि अपि सुरक्षाव्यवस्था सुदृढीकृतवन्तः। तेलंगानाराज्यस्य मुख्य निर्वाचनाधिकारी विकासराजः प्रोक्तवान् यत् राज्ये अनुच्छेदः 44,100 क्रियान्वितं कृतं, यस्मिन् 4 जनानां सभायां प्रतिबन्धो वर्तते। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन AIR इति चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्रमोदी उत्तराखण्डे सिल्क्यारसुरङ्गायाः बहिः आगतैः श्रमिकैः सह वार्तां कृतवान्। कथितवान् च यत् अनेन साहाय्याभियानेन अद्भुतसमूहकार्यं समुद्धृतम्। तत्रैव प्रधानमन्त्री साहाय्योद्धारभियानस्य प्रशंसाम् अपि कृतवान्। अवधेयं वर्तते यत् राज्ये 400 होराभ्यः अवरुद्धानां श्रमिकाणां
निष्कासनानन्तरं ह्यः राष्ट्रं सन्तोषम् अनुभूतवत्। सिल्क्यारातः बरकोटपर्यन्तं निर्माणाधीनायां सुरङ्गायाः स्खलनेन मासस्यास्य 12 दिनाङ्कतः एव एते श्रमिकाः अवरुद्धाः जाताः। श्रमिकाणां निष्कासनानन्तरम् एव प्रधानमन्त्री दूरभाषयन्त्रेण तैः समं वार्तां सहैव तेषां कुशलक्षेमं पृष्टवान्। एते श्रमिकाः सुरङ्गायां प्रतिदिनं भ्रमणं योगाभ्यासं च कुर्वन्ति स्म। एतैः श्रमिकैः प्रधानमन्त्रिणे उत्तराखण्डस्य मुख्यमन्त्रिणे पुष्करसिंहधामिने साहाय्योद्धारबलेभ्यः जनेभ्यश्च धन्यवादाः कथिताः। श्रीमोदिना कथितं यत् अनेन इदं सिद्धं जातं यत् सर्वैः मानवतायाः परिश्रमस्य च अद्भुतोदाहरणं प्रकटितम्। साहाय्याभियानमिदं भावात्मकं वर्तते। प्रधानमन्त्रिणा श्रमिकाणां धैर्यस्य वीरतायाश्च प्रशंसा विहिता। एतदतिरिच्य उत्तराखण्डस्य मुख्यमन्त्री पुष्करसिंहधामी अद्य राज्य चिन्यालीसौड् सामुदायिक स्वास्थ्य केन्द्रे निष्कासितैः श्रमिकैः सह मेलनं कृतवान्, यत्र ते श्रमिकाः चिकित्सकीयनिरीक्षणे सन्ति। सर्वेभ्यः श्रमिकेभ्यः 1 लक्ष रूप्यकाणि वितरिष्यति। अमेरिकादेशेन भारतीयछात्रेभ्यः कीर्तिमत्स्वरूपं 40,000,000 पारगमनपत्राणि वितरितानि। अमेरिकीयविदेशविभागेन एकस्मिन् वक्तव्ये समुद्घोषितं यत् अस्य वर्षस्य अक्टोबर् मासतः सितम्बर् मासं यावत् वैश्विकस्तरे 1 कोटितोप्यधिकानि पारगमनपत्राणि वितरितानि। नीति आयोगस्य मुख्यकार्यकारी अधिकारिणा BRV सुब्रह्मण्यम् इत्यनेन अद्य नवदिल्ल्याम् उच्चशिक्षाशिखरसम्मेलने प्रोक्तं यत् शिक्षाक्षेत्रे प्रौद्योगिक्याः महती भूमिका वर्तते। असौ प्रोक्तवान् यत् भविष्यकाले कृत्रिमबुद्धिमत्तायाः शिक्षाव्यवस्थायां महत्प्रभावः भविष्यति। सामाजिकविज्ञानक्षेत्रे अनुसन्धानस्य आवश्यकतायाः विषये अपि असौ चर्चां कृतवान्। नीत्यायोगः विदुषां कृते सर्वां सहायतां करिष्यति इति असौ सुनिश्चितवान्। प्रधानमन्त्री नरेन्द्र मोदी विश्व जलवायु परिवर्तन शिखर सम्मेलने भागग्रहणाय दुबई इत्येतस्य संयुक्तारब अमीरातस्य 2 दिवसीय यात्रायां भविष्यति। शिखर सम्मेलनमिदं देशानां 28तमस्य सम्मेलनस्य उच्चस्तरीयं प्रखण्डम् अस्ति। COP28 इति सम्मेलनं जलवायु परिवर्तने संयुक्तराष्ट्ररूपरेखा सम्मेलनाय अस्ति, यत् सम्मेलनमिदं दिसम्बर् मासस्य 12 दिनाङ्कं यावत् प्रचलिष्यति। देशानां सम्मेलनमिदं ऋतुदशापरिवर्तने आगताभ्यः समस्याभ्यः निवारणाय सामूहिककार्याचरणं प्रति अद्भुत अवसरं प्रददाति। अवधेयं वर्तते यत् ग्लास्गो इत्यत्र COP28 इत्यस्मिन् सम्मेलने प्रधानमन्त्रिणा भारतस्य महत्त्वपूर्णयोगदानस्य रूपेण पञ्चामृत नामकस्य 5 विशिष्टलक्ष्यस्य घोषणा विहिता आसीत्। प्रधानमन्त्रिणा तस्मिन् अवसरे मिशन लाइफ स्टाइल फॉर एन्वायरमेंट इति पर्यावरणाय जीवनशैल्याभियानस्यापि घोषणा विहिता आसीत्। जलवायुपरिवर्तनं भारतस्य G20 क्षेत्रमस्ति। भारतस्य अध्यक्षतावधौ नेतृभिः एतदर्थं घोषणा कृता। COP28 इति सम्मेलनमिदम् एतादृशभ्यः योजनाभ्यः विचारेभ्यः च अवसरं प्रददाति। प्रधानमन्त्री नरेन्द्र मोदी विकसित भारत संकल्प यात्रान्तर्गतं केन्द्रप्रशासनस्य कल्याणप्रदयोजनानां लाभार्थिभिः सह आभासीयमाध्यमेन श्वः वार्तां विधास्यति। यात्रायाः उद्देश्यं महत्त्वपूर्णयोजनाभिः प्रतिपुष्टेः अनन्तरम् इदं सुनिश्चीयते यत् एतासां योजनानां लाभः समुचितरीत्या सर्वान् लाभार्थिनः मिलति। प्रधानमन्त्री अवसरावसरे ड्रोन् केन्द्रस्यापि शुभारम्भं करिष्यति इति वार्ताः।